हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षार्थं भवतां स्वागतम्। इदानीम् अग्रे वयं पुनः कानिचन सूत्राणि स्वीकृत्य पठामः। इमानि सूत्राणि वयं स्वीकुर्मः। तत्र पञ्चसूत्राणि वयं स्वीकुर्मः। ङोः कुक्टुक्षरि डः सि ढुट् नश्च षितुक् ङमोर्हस्वाद् ङमुन्नित्यम्। एतानि सूत्राणि वयं पठामः। अत्र विशेषः कः इति चेत् अत्र एतावत्पर्यन्तम् अस्माभिः आदेशाः एव कृताः। सर्वत्र इको एनचि इत्यत्र इक् स्थाने यनादेशः, तथा सर्वत्र आदेशविधानमेव भवति। इवन् मकारस्य स्थाने अनुस्वारः, तथा अनुस्वारस्य स्थाने परसवर्णः, एवं सर्वत्र आदेशः एव आसीत्। इदानीम् इतः आरभ्य अत्र पञ्चसूत्राणि सन्ति, अन्ये कानिचन सूत्राणि सन्ति। तत्र आगमविधानं भवति। अत्र एतैः सूत्रैः तत्र आगमाः विधीयन्ते। इदानीं वयम् एकवारं प्रथमं आगमविधानं कथं भवति तद् दृष्ट्वा वयं ततः परम् इमानि सूत्राणि वयं पठामः। अत्र आदेशविधानं वयं जानीमः। आदेशो नाम शत्रुवत् आदेशः इति उच्यते। इत्युक्ते स्थानी कश्चन भवति। स्थानिनः स्थाने आदेशः तिष्ठति, स्थानी निर्गच्छति। अत्र यदा आदेशः भवति स्थानी निर्गच्छति अथवा स्थानी न श्रूयते, आदेशः एव श्रूयते। उदाहरणम् इको एनचि इत्यत्र सुधि उपास्यः इत्यत्र इकारः यनादेशात् परम् इकारः नैव श्रूयते। सुध्युपास्यः इत्येव भवति। तत्र सुधीयुपास्यः तथा इकारः नैव श्रूयते। अतः एव उच्यते आदेशः यदा भवति स्थानी निर्गच्छति। यदि स्थानी निर्गच्छति अतः एतादृशभावः अत्र शत्रुवत् भवति इति कारणेन आदेशः शत्रुवत् भवति इति उच्यते। यदा यदा आदेशः भवति तत्र स्थानिनः स्थानम् आक्रामति। तद्वयं सम्यक् जानीमः। तद्वत् एव आगमः इति वदामः चेत् मित्रवत् आगमः इति सूक्तिः। तत्र किं स्थानिनः निर्गमनं न भवति, स्थानी तथैव तिष्ठति। आगमः अपि स्थानिना साकं तिष्ठति। अत्र स्थानी अपि भवति, आगमः अपि भवति अन्तिमरूपे। स एव भेदः। आदेशः भवति चेत् स्थानी निर्गच्छति, आदेशः एव तिष्ठति। आगमः भवति चेत् स्थानी भवति, आगमः अपि भवति। अतः इदानीम् आदेशविधाने का समस्या आसीत्। इदानीं कस्यचित् वर्णस्य स्थाने अपरः वर्णः आदेशः भवति चेत् तत्र वर्णस्य स्थाने भवति चेत् चिन्ता नास्ति। सः वर्णः निर्गच्छति, पुनः नूतनः वर्णः आदिष्टः वर्णः तत्र भवति। परन्तु यत्र वर्णसमुदायः भवति तत्र शङ्का आसीत् अस्माकं। तत्र आदेशः वर्णसमुदायस्य आदिमवर्णस्य स्थाने भवति वा, अन्तिमवर्णस्य स्थाने भवति वा, मध्ये भवति वा, अथवा सम्पूर्णस्थानिनः स्थाने आदेशः भवति वा इति शङ्का आसीत्। तत्र अस्माभिः चत्वारि सूत्राणि अस्माभिः पठितानि आदेशविधानार्थं। तथा अत्र आगमविधानं पश्यामः चेत् आगमः इत्युक्ते कः? स्थानी भवति, स्थानिना सह आगमः अपि अन्तिमरूपे भवति इति आगमः, मित्रवत् आगमः। इदानीं स्थानी भवति चेत् अत्र स्थानिनः रूपं न परिवर्तते, तस्य पार्श्वे एव आगमः तिष्ठति इति ज्ञातम्। इदानीं प्रश्नः आयाति, स आगमः स्थानिनः पूर्वं भवति वा, स्थानिनः परं भवति वा, अथवा स्थानिनः मध्ये कुत्रचित् भवति वा? यदि वर्णद्वयं स्थानिनी भवति चेत् वर्णद्वयोः मध्ये आगमः भवति वा, आदौ भवति वा, मध्ये भवति वा, अन्ते भवति वा इति प्रश्नः आयाति। यथा आदेशे प्रश्नः आगतः तथा अत्रापि प्रश्नः आयाति। अत्र पुनः परिभाषासूत्रम् एकमस्ति।
अत्र आगमविधानार्थं परिभाषासूत्रमेकमस्ति, तेन अत्र स्पष्टी भवति। तत् सूत्रमेव आद्यन्तौ टकितौ। आद्यन्तौ टकितौ इत्यनेन सूत्रेण आगमः स्थानिनः कस्मिन् स्थाने आगमः भवति इत्येतत्तु आद्यन्तौ टकितौ इत्यनेन सूत्रेण निर्दिश्यते। इदानीम् एकवारं पदच्छेदम् अर्थं पश्यामः। अत्र पदद्वयं वर्तते। आदि अन्तौ एकं पदं, प्रथमा द्विवचनान्तं रूपं, टकितौ इत्येतदपि प्रथमा द्विवचनान्तं रूपम्। अस्तु, अत्र किमिति उच्यते? आद्यन्तौ, तत्र आदिः अन्तः। पुनः टकितौ इत्यत्र टक् इतौ इति अस्ति। अत्र इतौ इत्यत्र इत् अस्ति। स इत् शब्दः प्रतिवर्णम् अन्वेति, अतः टकारात् परम् इत्, ककारात् परम् इत्, अतः टित् कित् इति भवति। अतः पदद्वयम् आद्यन्तौ इत्यत्र आदिः अन्तः, टकितौ इत्यत्र टित् कित्, एतद् अवगम्यते मन्ये। टकारः ककारः इत् इति अस्ति। इत्येतत्तु टकारेण सह अपि अन्वेति, ककारेण सह अपि अन्वेति, अतः पृथक् लिखामश्चेत् टित् कित् इति भवति। अत्र टित् इत्यनेन किं ज्ञायते? टकारः इत् संज्ञकः यस्य तद् टित्, ककारः इत् संज्ञकः यस्य तत् कित्। इत्युक्ते प्रत्ययः वा भवतु, किमपि भवतु, एतद् वयं पूर्वं दृष्टवन्तः। ऐ उन् इत्यत्र नित् सूत्रम् इति वयं दृष्टवन्तः। किमर्थं? तत्र ऐ उन् इत्यत्र नकारः इत् संज्ञकः, अतः तत् सूत्रं नित् सूत्रम्। अनन्तरं ल्यप् इति प्रत्ययः, तत्र पकारः इत् संज्ञकः, अतः तत् सः प्रत्ययः पित् प्रत्ययः। तथा लित् प्रत्ययः अपि भवति, लकारस्य अपि संज्ञा भवति। अतः यत्र यत्र इत् संज्ञा भवति तेन संज्ञया एव तस्य नाम भवति। तथा अत्र पश्यामः टित् इत्युक्ते यत्र टकारः इत् संज्ञकः तत् टित्, यत्र ककारः इत् संज्ञकः तद् कित् इति उच्यते। अत्र किम् उच्यते? इदानीम् एतत्तु आगमविधानसूत्रम्। आगमस्य विधानं करोति। आगमः पूर्वं भवति वा परं भवति वा कुत्र भवति इति सूचयितुम् एतत् सूत्रम्। अतः अत्र आगमः एव टित् कित् इत्यस्य विशेषणं भवति। इत्युक्ते टित् आगमः, कित् आगमः। यदि आगमः टित् भवति चेत् तत्तुल्यं तस्य स्थानम् आदिः भवति। यदि आगमः कित् भवति चेत् तस्य स्थानम् अन्तः भवति। एकनिमिषम्, अत्र आगमः भवति। यदि आगमे अवश्यं कश्चन वर्णः इत्संज्ञकः भवति। यदि सः वर्णः टकारः भवति चेत् तर्हि सः आगमः टित् आगमः। यदि आगमे ककारः इत्संज्ञकः भवति चेत् सः आगमः कित् आगमः। अवगम्यते इति मन्ये। अतः टित् नाम टित् आगमः, कित् नाम कित् आगमः इति अर्थः। अत्र सूत्रार्थं पश्यामः चेत् यदि टित् आगमः भवति चेत् सः आगमः स्थानिनः आदौ भवति। यदि कित् आगमः भवति चेत् सः आगमः स्थानिनः अन्ते भवति। अतः आदिः नाम स्थानिनः आदिस्थाने भवति, अन्ते नाम स्थानिनः अन्ते भवति इति अर्थः। अत्र आदि अन्ते इति यदि उच्यते तेन किं ज्ञायते? अत्र अवयवबोधः जायते। उदाहरणम् आदि इति वदामः चेत् इदानीं कश्चन स्थानी अस्ति। स्थानिनः आदौ टित् आगमः भवति, स्थानिनः अन्ते कित् आगमः भवति। स्थानिनः आदौ टित् आगमः, स्थानिनः अन्ते कित् आगमः भवति। इदानीम् आदौ नाम यदि आगमयोजनात् परं
सः आगमः अपि स्थानिनः अवयवः भवति। यदि आगमः अस्ति, आगमः आदौ वा अन्ते वा भवति, आगमयोजनात् परं किं भवति, सः आगमः अपि स्थानिनः अवयवः भवति। अतः किम् उच्यते, टित् आगमः आद्यवयवः भवति, कित् आगमः अन्त्यवयवः भवति स्थानिनः. So after you add agama, the agama is not treated as a separate entity. It is actually part of sthani. It becomes a part of sthani, and from then on, along with agama, the sthani is considered along with agama. The agama cannot stand as a separate one. So that's the overall thing we need to remember here. So atah kim uchyate, अत्र आगमः नाम अत्र द्विधः आगमः भवति. टित् आगमः, कित् आगमः. टित् आगमः नाम यत्र टकारः इत्संज्ञकः सः आगमः टित् आगमः, यत्र ककारः इत्संज्ञकः सः आगमः किदागमः. यदि टित् आगमः भवति चेत् सः टित् आगमः स्थानिनः आदौ भवति, अतः सः टित् आगमः आद्यवयवः भवति स्थानिनः. यदा कित् आगमः भवति चेत् सः आगमः स्थानिनः अन्ते भवति, ततः परं सः आगमः, सः किदागमः स्थानिनः अन्त्यवयवः भवति. एतत् स्पष्टमिति मन्ये. इदानीम् अत्र कित् टित् इति वदामः चेत् कानिचन उदाहरणानि वयं पश्यामः. अत्र अस्माकं लघुसिद्धान्तकौमुदी पाठ्यक्रमे एतान् एव आगमान् वयं पठामः. अत्र कुक्, टुक्, धुट्, तुक्, ङुट्, नुट्, नुट् एवं 7 आगमाः सन्ति. अत्र सर्वत्र पश्यन्तु, ककारः वा टकारः वा अवश्यं तत्र इत्संज्ञकः अवश्यं भवेत्. अत्र कुक् इत्यत्र ककारस्य इत्संज्ञा. अत्र कथम् इत्संज्ञा एतत्तु वयं व्याख्यां दृष्ट्वा एव ज्ञातुं शक्यते, परन्तु अत्र कुक् इत्यत्र ककारः इत्संज्ञकः. अनन्तरं धुट् इत्यत्र टकारस्य इत्संज्ञा. इदानीं प्रथमं कुक् इति स्वीकुर्मः चेत् ककारस्य इत्संज्ञा भवति, अतः अयम् आगमः कित् आगमः. यदि कित् आगमः भवति चेत् सः आगमः स्थानिनः अन्ते भवति, आदौ न भवति. So if you have a sthani, the kit agama comes at the end of the sthani, not at the beginning. So कथं वयं स्थानिनं वयं कथं जानीमः इति चेत् तत्र षष्ठीस्थानीयोगा इत्यनेन यत्र षष्ठीनिर्देशः भवति तत्र तत् स्थानी इति ज्ञायते. इदानीं यदि तत्र कुक् इति कश्चन आगमः भवति चेत् सः कुगागमः स्थानिनः अन्ते भवति इति ज्ञातव्यम्. अत्र एते प्रत्ययाः न सन्ति, एते आगमाः, प्रत्ययाः न सन्ति, एते आगमाः. अस्तु, कुक् एतत् स्पष्टम्. इदानीं टुक् इति स्वीकुर्मः चेत् तत्रापि ककारः इत्संज्ञकः. ककारः इत्संज्ञकः भवति चेत् अन्त्यवयवः भवति अयमागमः, अतः अन्ते भवति अयमागमः. पुनः अग्रे धुट् इत्यत्र टकारस्य इत्संज्ञा, अतः अयमागमः आदौ भवति. पुनः तुक् इत्यत्र ककारस्य इत्संज्ञा, अयमागमः अन्ते भवति. पुनः ङुट् इत्यत्र अयमागमः टित् आगमः, अतः आदौ भवति. नुट्, नुट् इत्यत्रापि आद्यवयवत्वमेव दृश्यते. स्पष्टं वा एतावत्पर्यन्तं? तत्र एते आगमाः कुत्र भवन्ति तद्वयम् अग्रे पश्यामः. एतानि उदाहरणानि एव. अत्र कुक् इति कश्चन आगमः भवति चेत् सः आगमः अन्ते एव भवति, यतः तत्र ककारः इत्संज्ञकः. अत्र यदि कित् आगमः भवति चेत् अन्ते भवति, टित् आगमः भवति चेत् आदौ भवति इति एतत् ज्ञातव्यम् अत्र. अस्तु, अत्र प्रश्नाः सन्ति वा? नमस्ते महोदय. नमस्ते महोदय, टित् कित् तस्य विग्रहवाक्यम् एकवारं वदतु महोदय. तदेव टकारः इत् यस्य तद् टित्. अस्तु अस्तु महोदय, धन्यवादः. अस्तु.
अस्तु, इदानीम् अग्रे चरामः। अतः किं ज्ञायते, अन्ते आगमः सर्वदा आदौ वा अन्ते वा एव भवति, मध्ये वा अन्यत्र वा कुत्रापि न भवति। एतत् अत्र एकमेव सूत्रम् आगमविधानार्थं, तत् सूत्रम् एतदेव। इदानीम् अग्रे वयं क्रमशः तत्र पश्यामः चेत् पञ्चसूत्राणि सन्ति अग्रे। ङ्नोः कुक् टुक् शरि, तत्र कुक् आगमः टुक् आगमः भवति। अनन्तरं डः डः सी धुट् इत्यत्र ढुत् आगमः भवति। नश्च इत्यत्रापि ढुट् आगमः भवति। शी तुक् इत्यत्र तुक् आगमः भवति। ङमो ह्रस्वा ङमुन्नित्यम् इत्यत्र ङमुड् आगमः भवति। एतानि सर्वाणि अपि एकवारं यदि समयः अद्य भवति सर्वाणि अपि समापयितुं प्रयत्नं कुर्मः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।